पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम श्री गणेशाय नमः। ओम श्री सरस्वती देवै नमः। ओम श्री परमात्माने नमः। ओम श्री गुरुचरण कमलेभ्यो नमः। ओम गजाननं भूतगणादिसेवितं कपित्थजम्बूफलचारुभक्षणं उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वर पादपङ्कजं। ध्यानाभ्यासवशीकृतेन मनसा तन्निर्गुणं निष्क्रियं ज्योतिः किञ्चिन योगिनो यदि परं पश्यन्ति पश्यन्तु ते। अस्माकं तु तदेव लोचन चमत्काराय भूयाचिरं कालिन्दी पुलिनोदरे किमपि यन्नीलमो धावति यावनिरञ्जनं मजं पुरुषं जरन्तं संचिन्तयामि निखिले जगति स्फुरन्तं तावद्बुलात् सुरन्ति हन्तरिदन्तरे मे गोपस्य कोऽपि शिशुरञ्जनपुञ्ज मञ्जुः न विद्या येषां शरणं तिष्ठन्नत्स गुणाः परित्यक्ता लोकैरपि वृजिनयुक्ताः श्रुतिजडाः शरण्यं यमतेऽपि प्रसृतगुणमाश्रितसृजना विमुक्तस्तं वन्दे यदुपतिमहं कृष्णममलं यस्य श्रीकर्णार्णवस्य कर्णालेशेन बालो ध्रुवः श्रेष्ठं प्रप्राप्य समार्यधाम समगाद्रं कप्य विन्द्रच्छ्रियं याता मुक्तिमजामिला पतिता श्रद्धोऽपि पूज्यो भवेत् तम श्रीमाधवमाश्रितेष्टतमहं नित्यं शरणं भजे। ओम शमनो मित्रः शमवरुणः शमनो भवत्वर्यमा शमन इन्द्रो बृहस्पतिः शमनो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारम् अवतु अवतु मामवतु वक्तारम्। ओम शान्तिः शान्तिः शान्तिः। अथ श्री विष्णु सहस्रनाम स्तोत्रम्। ओम यस्य स्मरणमात्रेण जन्म संसार बंधनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमः समस्त भूतानामादिभूताय भूभृते अनेक रूप रूपाय विष्णवे प्रभविष्णवे। श्री वैशंपायनुवाच। श्रुत्वा धर्मान् शेषेण पावनानित्स सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। श्री युधिष्ठिरोवाच। किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभं को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसार बन्धनात्। श्री भीष्मोवाच। जगत्प्रभुं देवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषम् अव्ययं ध्यायन् स्तुवन् नमसश्च यजमानं मस्तमेवच अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मंगलानामच मंगलं दैवतं देवतानामच भूतानां यो अव्ययः पिता यत सर्वाणि भूतानि भवन्त्यादि युगागमे यस्मिस् प्रलयं यान्ति पुनरेव युगक्षये
तस्य लोक प्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयाप्यहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ओम विष्णुं जिष्णुं महाविष्णुं प्रभु विष्णुं महेश्वरम् अनेक रूपम दैत्यांतं नमामि पुरुषोत्तमम्। ओम ओम विश्वं विष्णुर्वषट्कारो भूत भव्य भवत् प्रभुः भूतकृत भूत भृत भावो भूतात्मा भूत भावनः भूतात्मा परमात्मा च मुक्तानां परमां गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो अक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थाणुर्भूतादिर्निधिरव्ययः संभवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूः शंभुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमर प्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्ट स्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभुतश्रीकुब्धाम पवित्रं मंगलम परम ईशानः प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रम क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अज सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपीरमेयात्मा सर्वयोगविनिः श्रुतः वसुर्वसुमनाः सत्यः समात्मा समितः समः अमोघः पुंडरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशीरा बभ्रुर्विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतः स्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविद्व्यांगो वेदांगो वेदविद् कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूः चतुर्द्रष्टश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्राशुर्मोगः शुचिर्जितः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् मेयात्मा महाद्रिधृक् महेश्वासो महिर्भर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सूतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः संधाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिहा गुरुर्गुरुत्तमो धामः धाम सत्यः सत्यपराक्रमः निमिषो अनिमिषः स्त्रग्वी वाचस्पतिरुदारधिः अग्रणीर्ग्रामणीः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृत्तः संप्रमर्दनः अह संवर्तको वनिर्नीलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जन्हुर्नारायणो नरः असंख्येयो अप्रमेयात्मा विशिष्टः शिष्टकृच्छुच्छिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः
वर्धनो वर्धमानस्य विविक्तः श्रुतिसागरः सुभुजो धुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः रिद्धः स्पष्टाक्षरो मंत्रश्चंद्रां शुरभास्कर द्युतिः अमृतां शुद्धो भानुः शशबिन्दुः सुरेश्वरः औषधं जगत सेतुः सत्यधर्म पराक्रमः भूतभव्य भवन्नाथः पवनः पावनो अनलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृति युगावर्तो नैकमायो महाशनः अदृश्यो अव्यक्तरूपस्य सहस्रजिदनन्तजीत् इष्टो विशिष्ट शिष्टेष्टः शिखण्डी नेवशवृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महिद्धरः अच्युत प्रतित प्राण प्राणदो वासवानुजः अपामनिधिरधिष्ठानम अमप्रमत्तः प्रतिष्ठितः स्कंद स्कंदधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेव पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भ शरीरभृत् महेर्धिरिद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शर्वो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महिद्धरो महाभागो वेगवान् मिताशनः उद्भव क्षोभणो देवः श्रीगर्भः परमेश्वरः कर्णं कर्णं कर्ता विकर्ता गहनो गृहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परर्दिः परमस्पष्टस्तुष्टः पुष्टः सुभेक्षणः पद्मनाभो रामो विरामो विरजो मार्गो नेयो नयो अनयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुंठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावर स्थाणुः प्रमाणं बीजमव्ययम् अर्थो अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्थविष्ठो अभुर्धर्मयूपो महामकः नक्षत्र नेमिर्नक्षत्री क्षमः क्षामः समिहनः यज्ञ इज्जो महेशश्च क्रतुः सत्रं सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदां पतिः यज्ञ इज्जो महेशस्य क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुख मुखः सूक्ष्मः सूक्ष्मः सुखदः सुहृतः मनोहरो जीत क्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्त धर्मकृत् धर्मी सदसतक्षरं क्षरमक्षरमः अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभिस्थिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपितिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो अमृतपः सोमः पुरिजित पुरुषोत्तमः विनयो जयः सत्यसन्धो दाशार्ह सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो अमित विक्रमः अम्भो निधिरनन्तात्मा महोदधीशयो अन्तकः अजो महारः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेण कर्णकाङ्गी गुयो गभीरो गहनो गुप्तश्चक्र गदाधरः
वेदाः स्वांगो अजितः कृष्णो दृढ संकर्षणो अच्युतः वर्णो वार्णो वृक्षः पुष्कराक्षो महामनाः भगवान् भगानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गति सत्तमः सुधन्वा खंड परशुरुदारुणो द्रविणप्रदः दिवि स्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामा सामग साम निर्वाणं भेषजं भीषक संन्यासः कृच्छमः शांतो निष्ठा शांतिः परायणम् शुभांग शांतिदः स्रष्टा कुमुदः कोलेशयः गोहितो गोपीर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमतांवरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमालोकत्रयाश्रयः स्वक्ष स्वंग शतानंदो नंदिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः उद्दीर्णः सर्वतश्चक्षुर्निशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोक शोकनाशनः अर्चिस्मान् अर्चितः कुंभो विशुद्धात्मा विशोधनः अनिरुद्धः अप्रतिरथः प्रद्युम्नो अमितविक्रमः कालनेमिनिहा वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशव केशिया हरिः कामदेव कामपाल कामिकान्तः कृतागमः अनिर्देश्यो पूर्विष्णुर्वीरो अनंतो धनंजयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्मविद् ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारण प्रियः पूर्णः पुरयिताः पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुरसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भुतिः सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवास सुयामुनः भूतावासो वासुदेवः सर्वासु नीलयो अनलः दर्पः दर्पदो दृप्तो दुर्धरोथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः ऐकोनेकः सवकः किं यत्तत्पदम् अनुत्तमं लोकबन्धुर्लोकनाथो माधव भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगच्छन्दनांगदी वीरः विषम शून्यो मृताशीरश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधा धराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रभृतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृंगो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूश्चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेद विधेयकपात समावर्तो निवृत्तात्मा दुर्जय दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभांगलोक सारंगः सुतंतुस्तंतु वर्धनः इंद्रकर्मा महाकर्मा कृताकर्मा कृतागमः उद्भव सुंदर सुन्दोरत्ननाभ सुलोचनः अर्को वाजसनः श्रृंगी जयंत सर्वमिञ्जयी सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महाल्दो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दः पर्जन्यः पावनो अनलः अमृताशु अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभ सुव्रत सिद्ध शत्रुजित् शत्रुतापनः न्यग्रो दोदुम्बरो अश्वत्थश्चाणु चाणुरांध्र निषुधनः सहस्रार्ची सप्तजिह्वः सप्तैधाः सप्तवाहनः अमूर्तिरनगो अचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृशः स्थूलो गुणभृन्निर्गुणो महान् अधृत स्वधृत स्वास्य प्रग्वंशो वंशवर्धनः भारभृत् कथितो योगी योगीश सर्वकामदः आश्रम श्रमण श्याम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दंडो दमयितादमः अपराजितः सर्वसो नियंता नियमो अयमः वेद्यो सत्ववान सात्विक सत्य धर्म परायणः अभिप्रायः क्रियारो अर्ह प्रियकृत प्रीति वर्धन
विहाय सगतिरि ज्योतिः सुरुचिर्हुद्भुग् विभुः रविर्विरोचन सूर्यः सविता रविलोचनः अनंतो हुतभोक्ता सुखदो नैकजो अग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भूतः सनातनमः कपिलः कपिरप्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः रौद्रः कुण्डली चक्री विक्रमविर्जित शासनः शब्दादिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणाक्षमणावरः विद्वत्तमो वीतभयः पुण्यश्रवण कीर्तन उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षण संतो जीवन पर्यवस्थितः अनंतरूपो अनंत श्रीर्जित्मनुर्भयापः चतुरश्रो कबीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिरांगदः जननो जन्मादिर्भीमो भीम पराक्रमः आधार निलयो धाता पुष्पहास प्रजागरः ऊर्ध्वगः सत्पथाचार प्राणद प्रणवपणः प्रमाणं प्राणनीलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु सरातिग भूर्भुवस्व स्वस्थरुस्तारः सविता प्रपितामह यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहन यज्ञभृद्यज्ञ कृद्यज्ञी यज्ञभुग्यज्ञ साधनः यज्ञान्तकृद्यज्ञ गुह्यं मन्नाद एवच आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकी नंदन सृष्टा क्षितिश पापनाशनः शंखबृन्नंदकी छत्री शारंग धन्वा गदाधरः रथांगपाणिरक्षोभ्य सर्वप्रहरणायुधः ओम नमः इति। अब यहाँ इसकी स्तुति जी। ओम इतिदं कीर्तनीयस्य केशवस्य महात्मनः नाम सहस्रं दिव्यानाम शेषेण प्रकीर्तितम् य इदं शृणुया नित्यं यस्यापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किंचित् सो अमुत्रेत् स मानवः वेदान्तको ब्राह्मण शात् क्षत्रिय विजयी भवेत् वैश्यो धन समृद्ध शात् शूद्र सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थ प्राप्नुयात् कामान् वाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान्य सदोत्थाय शुचिस्तद्गत मानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यश प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियम् आप्नोति श्रेयः प्राप्नोत्यानुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूप गुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येत्तापन्न आपद दुर्गण्यातितरात्याशु पुरुषोत्तमं स्वनाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाश्रयो मर्त्यो वासुदेव प्रायण सर्वपाप विशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं स्तवं भवतो इमं स्तवम् अधियानः श्रद्धा भक्ति समन्वितः युज्येत्तात्म सुख शांति श्रीधृति स्मृति कीर्ति भीः न क्रोधो न संवत्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्योः सचन्द्रार्क नक्षत्रा खं दिशो भूर्महो दधीः वासुदेवस्य वीर्येण विद्रुत्तानि महात्मनः ससुरासुर गंधर्वं सयक्षोरगराक्षसं जग्वशे वर्ततेदं कृष्णस्य सचराचरम् इंद्रियाणि मनोबुद्धिः सत्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानवाचारः प्रथम परिकल्पते आचार प्रभावो धर्मो धर्मस्य प्रभरुच्यतः ऋषय पितरो देवा महाभूतानि धातव जंगमा जंगम चेदम जगन्नारायणोद्भवम् योगो ज्ञानं तथा सांख्यं विद्याः शिल्पादि कर्मत्स वेदाः शास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् ऐको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुग्व्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं
पठेत इच्छेत पुरुषः श्रेयः प्राप्तुं सुखानिच्च विश्वेश्वरमजं देवं जगत प्रभवाप्यं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम्। ॐ पद्मपत्र विशालाक्ष पद्मनाभ सुरोत्तम भक्तानां मनुरक्तानां त्राता भव जनार्दन। ओम शांति।